निर्माणाय या शिक्षा व्यवस्था अपेक्षिता सा अत्र सूचिता अस्ति। भवन्तः जानन्ति विद्यालयीय शिक्षा उच्चशिक्षा इति शिक्षा व्यवस्था द्विधा कल्पिता अस्ति। शिक्षा नीतिः प्रथमम् आयाति, तदनुसारं तदनन्तरं राष्ट्रीय पाठ्यचर्या निर्माणं भवति। NCERT तत् कार्यं करोति। तदनन्तरं राज्य पाठ्यचर्या अपि निर्मिता भवति। तत्र SCERT इति राज्य संस्था तत्र प्रमुखपात्रं वहति। तदनन्तरं पाठ्यपुस्तक निर्माणं भवति। राज्य पाठ्यपुस्तक समितिः तत् कार्यं करोति। तदनन्तरं नूतन पाठ्यपुस्तकानां पाठनाय सम्पूर्णे राज्ये अथवा प्रतिराज्यं समग्रे देशे शिक्षक प्रशिक्षणं भवति। तदनन्तरं सार्वत्रिकरूपेण पाठानां नूतनपद्धत्या नूतननीति अनुसारं पाठनस्य क्रियान्वयनं भवति। इदानीं प्रथमसोपानं प्रथमचरणं सम्पन्नं, शिक्षानीतिः आगता। इतः परं यानि 4 सोपानानि सन्ति, 4 घट्टाः सन्ति, तेषु सर्वेषु अपि संस्कृतज्ञैः अस्माभिः सक्रियैः भूत्वा तत्र संस्कृतहितरक्षणाय संस्कृतार्थं यादृशी व्यवस्था कल्पनीया तदर्थं प्रयत्नः करणीयः। असावधाने सति प्रयत्नस्य न्यूनतायां सत्यां क्षतिः भवितुमर्हति। अतः मम एषा विशिष्टा प्रार्थना यत् अस्माकं इतः परं कार्यम् इतोपि अधिकम् अस्ति इति। अद्यैव कार्यस्य आरम्भः भवति। यथा तत्र केन्द्रसर्वकारस्य स्कूल् शिक्षायाः शिक्षा सचिवा किञ्चित् निवेदनं सर्वत्र प्रकाशितवती यत् सर्वैः अपि शिक्षकैः राष्ट्रीय पाठ्यचर्या सन्दर्भे स्वीयम् अभिमतं वक्तव्यम्। इनोवेट इंडिया इत्यस्य यत् जालपुटमस्ति तस्मिन् जालपुटे शिक्षकैः गत्वा तत्र या प्रश्नावली दत्ता तस्याः उत्तरलेखनरूपेण अस्माभिः अस्माकम् अभिप्रायाः तत्र वक्तव्याः इति सर्वैः अपि संस्कृतशिक्षकैः तत् कार्यं करणीयम्। श्रीमान् अजित पण्ड महोदयः भवद्भ्यः सर्वेभ्यः तस्य लिंक प्रेषयेत् एव अथवा प्रेषितवान् अपि स्यात्, भवतु नाम अग्रे भविष्यति। तर्हि तेन माध्यमेन अद्य तत् जालपुटं तद् उद्घाटितमस्ति। 31 अभ्यन्तरे सर्वैः अपि तत्र अभिप्रायः दातव्यः। 31 पर्यन्तमेव कालावधिः अस्ति। एवम् इदानीम् अद्य आरभ्य अस्माकं सक्रियतायाः प्रारम्भः जातः इति चिन्त्यताम्। पुनश्च राज्ये किमर्थमहम् एतत् वदामि इत्युक्ते तत्र नूतनशिक्षानीतौ अपि भिन्नभिन्नघट्टाः सन्ति। भवन्तः जानन्ति तत्र प्रिपरेटरी पीरियड्, फण्डमेण्टल् लेवल्, अनन्तरं प्रिपरेटरी लेवल्, मिड्ल् लेवल्, अनन्तरं सेकेण्डरी लेवल् इति स्कूल् शिक्षायां ये 4-5 घट्टाः दर्शिताः। इदानीं नूतनशिक्षानीतौ त्रिभाषासूत्रं तु यथा पूर्वं भविष्यति इति उक्तं। तत्र एकः एव परिष्कारः कृतः यत् पूर्वं तावत् प्रथमभाषा, द्वितीयभाषा, तृतीयभाषा इति काचित् व्यवस्था उक्ता आसीत्। हिंदी क्षेत्रे एवं अन्यक्षेत्रे एवं इत्यादिरूपेण काचित् व्यवस्था कल्पिता आसीत्। यद्यपि सा व्यवस्था ताः सूचनाः सर्वेषु राज्येषु समानतया न अनुसृताः, तथापि तत्र कश्चन निर्देशः आसीत्। इदानीं वैशिष्ट्यं किम् इत्युक्ते भाषात्रयं पठनीयम् इति प्रथमः अंशः। तत्र संविधानस्य 8मसूच्यां याः भाषाः भवन्ति तासां तत्र प्रवेशः स्यात्, परन्तु तत्र
तावदेव उक्तवान् उक्तमस्ति शिक्षानीतौ भाषात्रये काः काः भाषाः भवेयुः इत्यस्य निर्णयं राज्यानि कुर्वन्ति इति। अतः इदानीं राज्यं कथं निर्णयं करोति इति प्रश्नः अस्ति। पुनः कस्याः कक्षायाः आरम्भः कां कक्षां यावत् इति विषयमपि राज्यं निश्चयं करोति इति द्वितीयः अंशः। पुनश्च यदा पाठ्यचर्या निर्माणं भवति भाषात्रयं भवति चेदपि तत्र प्रतिभाषां कति अङ्कानां प्रश्नपत्रं तस्य निर्णयः भवेत्, सप्ताहे कति अवधयः तस्य निर्णयः करणीयः। बहुधा वयम् इतः पूर्वं दृष्टवन्तः यत् आङ्ग्लभाषायाः अथवा मातृभाषायाः 5-6 अवधयः भवन्ति चेत् सप्ताहे संस्कृतस्य अवधित्रयमेव अथवा अवधिचतुष्टयम् एवं सर्वं भवति स्म। अङ्काः समानाः, पाठ्यपुस्तकगात्रं समानं, परन्तु साप्ताहिक अवधिषु भेदाः सन् इत्यादि। तर्हि अस्माभिः तत्र संस्कृतहितरक्षणाय पाठ्यचर्या लेखनसन्दर्भे अस्माभिः तत्र जागरूकता करणीया। यत्र वक्तव्यं यत्र सम्भाषणं करणीयं तत्र तद्विषये सम्भाषणं करणीयं भवति, अपेक्षा प्रकटनीया भवति। पुनश्च इदानीं तु तत्र शिक्षानीतौ पाठ्यपुस्तकलेखन संस्कृतपाठ्यपुस्तकानां लेखनसन्दर्भे 4th अध्याये 17 अनुच्छेदे फण्डमेण्टल् लेवल् तः मिड्ल् लेवल् पर्यन्तं सरलमानकसंस्कृतेन पाठ्यपुस्तकानि संस्कृतस्य संस्कृतमाध्यमेन पाठनाय पाठ्यपुस्तकानि लेखनीयानि इति कश्चन निर्देशः अस्ति। अर्थात् प्रथमकक्षातः 8मकक्षापर्यन्तम् एव पाठ्यपुस्तकलेखनाय निर्देशः अस्ति। 9-10योः 11-12योः संस्कृतपाठ्यपुस्तकलेखनसन्दर्भे तत्र कोऽपि निर्देशः नास्ति। एतदपि अस्माभिः द्रष्टव्यम्। परन्तु एतदपि उक्तमस्ति सेकेण्डरी लेवल् मध्ये विदेशी भाषाणां पाठनं कर्तुं शक्यते इति उक्तम्। स्किल्स् पाठनं मिडल् लेवल् सेकेण्डरी लेवल् उभयत्रापि उक्तमस्ति। स्किल्स् पाठनं क्लासिकल् लैंग्वेजेस् अपि सेकेण्डरी लेवल् मध्ये पाठयितुं शक्यते इति उक्तम्। इदानीं संस्कृतं 3भाषासूत्रे अपि भवति, क्लासिकल् लैंग्वेजेस् मध्ये अपि भवति, परन्तु तस्य निर्णयं कः करोति? तत्र 9-10योः संस्कृतं भवति वा न वा इत्यत्र इदानीं कोऽपि तत्र निर्देशः नास्ति, किञ्चित् अस्पष्टता अस्ति। तस्य निर्णयं राज्यमेव करोति। चिन्तयतु, तत्र समस्या का इत्युक्ते यदि 9-10योः संस्कृतस्य अवसरः नास्ति, पाठनं नास्ति, 11-12योः संस्कृतपाठनस्य अवसरः नास्ति, तर्हि केवलम् 8मपर्यन्तं संस्कृतं पाठयति इति स्थितिः अस्ति चेत् तदनन्तरं 4 वर्षाणि यदि छात्रः संस्कृतं न पठति तर्हि अनन्तरं कालेज् मध्ये तु सः संस्कृतं न स्वीकरिष्यत्येव। यूनिवर्सिटी कालेज् एंड यूनिवर्सिटीस् मध्ये संस्कृतछात्राः न भविष्यन्ति। संस्कृतमहाविद्यालये, संस्कृतविश्वविद्यालये अथवा BA MA इत्यादि कक्षासु संस्कृतं न भवेत्। 10 वर्षाभ्यन्तरे उच्चशिक्षातः संस्कृतं सम्पूर्णतः निष्कासिता भवेत्। एवं न भवेत्, यतः एतस्यां शिक्षानीतौ अपि उक्तमस्ति विद्यालयस्तरतः प्राथमिकस्तरतः उच्चशिक्षापर्यन्तं, प्रथमकक्षातः उच्चशिक्षापर्यन्तं सर्वेषु स्तरेषु संस्कृतपाठनव्यवस्था करणीया इत्यपि कश्चन निर्देशः अस्ति। एतेषां सर्वेषाम् अस्माभिः इदानीम् उपयोगः करणीयः। तस्य बलं स्वीकृत्य अस्माभिः सक्रियैः भूत्वा सर्वेषु स्तरेषु संस्कृतं पाठितं भवेत् इति व्यवस्था इदानीं भवेत् इति अस्माभिः द्रष्टव्यम् इति। एतदर्थम् अहम् एतं विषयम् उक्तवान्, न तु चिन्ताम् उत्पादयितुं, न तु अन्यथा। तत्र वयं प्रयत्नं कृत्वा संस्कृतस्य रक्षणं कुर्याम सेकेण्डरी लेवल् मध्ये अपि इति।
भाषायां सर्वस्तरेषु संस्कृतं भवति भवेत् इति एकः विषयः। इदानीं द्वितीयः विषयः तत्रैव 4th अध्याये 17 अनुच्छेदे उक्तमस्ति यत् तत्र कश्चन शब्दप्रयोगः कृतः संस्कृत नॉलेज सिस्टम्स् इति। तस्य आशयः कः? इंडियन नॉलेज सिस्टम्स् इति शब्दः भवद्भिः श्रुतः स्यात् इतः पूर्वं यथा बहवः तत्र बहुत्र सः शब्दः प्रयुक्तः। अर्थात् इंडियन नॉलेज सिस्टम्स् इत्युक्ते सर्वासु अपि भारतीयभाषासु यत् ज्ञानभण्डारमस्ति, ज्ञानस्य विविधशाखाः ये सन्ति ते सर्वे अपि अन्तर्भवन्ति। परन्तु संस्कृत नॉलेज सिस्टम्स् इति कथनेन संस्कृतवाङ्मये यत् ज्ञानमस्ति, ज्ञानस्य विविधशाखाः सन्ति, तासाम् उल्लेखः भवति। एतस्य संस्कृत नॉलेज सिस्टम्स् इति शब्दस्य व्यापकप्रयोगेण प्रचारेण तस्य विवरणेन तत्सम्बन्धे वार्तापत्रादिषु लेखनेन सोशियल् मीडिया मध्ये तस्य विषयाणां तत्रत्य विषयाणाम् उपस्थापनेन संस्कृतभाषायाः उपयोगितायाः प्रासङ्गिकतायाः आवश्यकतायाः स्थापनं भवति। तदर्थम् अस्माभिः इदं प्रथमतया प्रयुक्तस्य संस्कृत नॉलेज सिस्टम्स् इति शब्दप्रयोगस्य पुनः अतिरिक्तः प्रचारः करणीयः, तस्य व्याख्यानं करणीयम् अस्माभिः इति एकः विषयः। अपरः विषयः संस्कृत नॉलेज सिस्टम्स् इत्यस्य तत्र तदन्तर्गत विषयाणां कतिचन अपि केषाञ्चन विषयाणामपि तत्र शिक्षानीतौ उल्लेखः अस्ति यत् मैथमेटिक्स्, फिलासफी, साइंस, आर्ट्स्, कला, सोशियल् स्टडीस् अथवा एन्वैरन्मेण्ट्, प्रकृति सम्बद्ध विषयाः एवं बहूनां विषयाणां तत्र उल्लेखः अस्ति। भवन्तः तत् द्रष्टुं शक्नुवन्ति। वयमपि वदामः संस्कृतवाङ्मये विद्यमान ज्ञानशाखानां सर्वासां यम् उल्लेखं कुर्मः। साइंस् इन् संस्कृत इति पुस्तके बहवः विषयाः सन्ति, प्राइड् आफ् इण्डिया इति पुस्तके संस्कृतभारत्याः बहवः विषयाः सन्ति, सर्वे संस्कृत नॉलेज सिस्टम्स् अन्तर्गताः। इदानीं तत्र अपरमपि उक्तमस्ति, नाम तत् किमर्थं तत्र उक्तम् इत्युक्ते संस्कृतभाषायाः अपि च संस्कृत नॉलेज सिस्टम्स् इति ये विषयाः सन्ति तेषां सम्बन्धकल्पनं करणीयं। पाठनसमये तेषां विषयाणामपि पाठनं करोति चेत् सार्थकता भवति, पुनश्च प्रभावी भवति, आकर्षकं भवति इति तत्र कथनस्य तात्पर्यं। पुनश्च पाठनाय पाठ्यपुस्तकलेखनाय सरलमानकसंस्कृतम् इत्यस्य उपयोगः करणीयः। सिम्पल् स्टाण्डर्ड् संस्कृत इति तत्र शब्दप्रयोगः कृतः। तस्य अर्थः कः इत्युक्ते केन्द्रसर्वकारेण राष्ट्रिय संस्कृत परिषद् इति स्थापितः आसीत्। संस्कृतविषये नीतिनिर्णयार्थं चरमसमितिः सा, तया समित्या पञ्चवर्षेभ्यः प्राक् एवं निर्णयः कृतः यत् विद्यालयादिषु विश्वविद्यालयादिषु संस्कृतपाठनस्य माध्यमभाषारूपेण सरलमानकसंस्कृतस्य प्रयोगः करणीयः। पुनश्च छात्राणाम् अध्यापकानां संवादस्य माध्यमरूपेण, विद्यालयपरिसरेषु संवादस्य माध्यमभाषारूपेण, कार्यक्रमादीनां मनोरञ्जनादीनां माध्यमभाषारूपेण च सम्पर्कस्य माध्यमभाषारूपेण, शोधप्रबन्धानां माध्यमभाषारूपेण सरलमानकसंस्कृतस्य प्रयोगः करणीयः इति। सरलम् इति भाषायाः सरलत्वस्य प्रतिपादकं तत्, मानकम् इति भाषायाः पाणिनीयत्वस्य, शुद्धत्वस्य, संस्कृतत्वस्य प्रतिपादकम्। एवं सरलमानकसंस्कृतभाषा प्रयोक्तव्या इति कश्चन निर्देशः अस्ति। पुनश्च संस्कृतस्य संस्कृतमाध्यमेन पाठनीयम् इति। संस्कृतस्य संस्कृतमाध्यमेन पाठनं नाम आरम्भे स्वल्पम् एवं संस्कृतमाध्यमं कृत्वा क्रमशः अधिकमधिकं करणीयम् इति आशयः। प्रथमदिने एव 100% संस्कृतमाध्यमम् इति चिन्तनीयं नास्ति। 10%, 20%, पुनः अनन्तरं 30% एवम् अधिकमधिकं क्रियताम् इति तस्य कथनस्य आशयः। किमर्थं तद् उक्तम् इति अपि अस्माभिः अवगन्तव्यम्।
संस्कृत भाषा इति भाषापदं यदस्ति तस्य वयं भाषा संस्कृतेन वदामः, संस्कृतभाषया वदामः इति शब्दप्रयोगं कुर्मः। संस्कृतेन, संस्कृतभाषया इति तृतीया विभक्तिः किमर्थम् इति पृष्टे सति करणे तृतीया इति वयं कर्तृकरणयोः तृतीया इति सूत्रं जानीमः। करणे, साधने, उपकरणे तृतीया विभक्तिः इति। अर्थात् संस्कृतभाषा साधनमस्ति, उपकरणमस्ति। कस्य उपकरणं? विविधक्रियाणां सम्पादनाय उपकरणम्। काः क्रियाः? भाषणं, पठनं, लेखनं, सूचनम्, आज्ञापनं, कथनं, चर्चनं, क्रयणं, यानि यानि कार्याणि सन्ति तानि सर्वाणि अपि कार्याणि वयं भाषया कुर्मः। अर्थात् संस्कृतभाषया वदति, संस्कृतेन सूचयति, संस्कृतेन पृच्छति, संस्कृतेन आज्ञापयति, संस्कृतेन चिन्तयति, संस्कृतेन क्रीणाति। एवं प्रकारेण सर्वाणि अपि कार्याणि संस्कृतभाषया करोति। भाषायाः तर्हि शिक्षणं नाम किम् इति पृच्छति चेत् बोधनम्, अभ्यासः इति शब्दद्वयम् अवगच्छामः। विषयाणां बोधनं भवति, भाषायाः अभ्यासः भवति। गणितविषयस्य बोधनं भवति, विज्ञानस्य बोधनं भवति, इतिहासस्य बोधनं भवति, शास्त्रस्य बोधनं भवति, काव्यस्य बोधनं भवति। एवं भाषायाः अभ्यासः भवति, न तु बोधनम्। व्याकरणस्य बोधनं भवति, भाषायाः अभ्यासः। अभ्यासः इत्युक्ते तर्हि कः? एतानि कार्याणि कथं वक्तव्यं तस्य अभ्यासकार्याणि, कथं सूचयेत् तस्य अभ्यासः, कथं पृच्छेत् तस्य अभ्यासः, कथम् आज्ञापयेत् तस्य अभ्यासः, कथं वर्णयेत् तस्य अभ्यासः। एवं भाषाशिक्षणस्य स्वरूपमेव अस्माभिः परिवर्तनीयम्। इदानीं वयं बोधनं कुर्वन्तः स्मः। कक्ष्यासु बोधनं करोति, बोधने शिक्षककेन्द्रितं भवति बोधनम्, अभ्यासे छात्रकेन्द्रितत्वं भवति। बहवः अंशाः सन्ति, अहम् इदानीं तत्र विस्तरेण न वदामि। एतस्यां शिक्षानीतौ तस्य कथं पाठनीयम् इति विषये एव अधिकं चिन्तनमस्ति। क्षणम् सद्यः यूजीसी द्वारा काचित् राष्ट्रियसङ्गोष्ठी आयोजिता आसीत् शिक्षानीतिसन्दर्भे। तस्यां गोष्ठ्यां प्रधानमन्त्री मान्य नरेन्द्र मोदी महोदयः भाषमाणः एकं विषयम् उक्तवान्। एतस्यां शिक्षानीतौ एवम् अस्ति यत् अद्यपर्यन्तं शिक्षणे किं चिन्तनीयम् इति विषये अवधानमासीत्, आग्रहः आसीत्, बलमासीत्। इदानीम् एतस्यां शिक्षानीतौ अथवा इतः परं शिक्षणे कथं चिन्तनीयम् इति विषये बलं भविष्यति। किं चिन्तनीयम् इत्यत्र न कथं चिन्तनीयम् तदेव अत्र संस्कृतशिक्षणे अपि अन्वेति। किं पाठनीयम् इति मुख्यं न, कथं पाठनीयम् इति मुख्यम्। किमर्थं पाठनीयं, कथं पाठनीयम् इति। एतत् किमर्थं पाठनीयम् इत्युक्ते संस्कृतं किमर्थम् इति अर्थः न। यः कोऽपि पाठबिन्दुः चिन्त्यते चेत् तद् किमर्थम् इति। इदानीम् उदाहरणार्थम् आरम्भे वयं सन्धिपाठं कुर्मः। शास्त्राध्ययनाय, काव्याध्ययनाय सन्धिपाठः आरम्भे आवश्यकः, परन्तु भाषाप्रयोगाय सन्धिः प्रथमं न, कारकं प्रथमम् आवश्यकं भाषाप्रयोगाय। तर्हि किमर्थं पाठयति? भाषाप्रयोगाभ्यासाय पाठयति वा, शास्त्राध्ययनाय पाठयति वा? अष्टमकक्षायां शास्त्राध्ययनाय न पाठयति, भाषाप्रयोगाय पाठयति। तर्हि किमर्थम् इत्यस्य निश्चयानुसारं
पाठबिन्दुः कः इति। शास्त्राय चेत् सन्धिं पाठयतु, काव्याध्ययनाय सन्धिं पाठयतु, प्रयोगाय चेत् प्रथमकारकं पाठयतु। एवं प्रथमप्रश्नः किमर्थम् इति, द्वितीयप्रश्नः भवति कथम् इति, कथं पाठनीयम् इति। एतयोः द्वयोः निर्णयानन्तरं किं पाठनीयम् इति आगन्तव्यम्। एवं पेडगाजी विषये, भाषापाठनविषये बहवः एतादृशाः विषयाः सन्ति चिन्तनीयाः। तादृश अंशाः अपि अत्र शिक्षानीतौ उक्तः। अतः संस्कृतस्य संस्कृतमाध्यमेन पाठनम् इति तत्र निर्देशः दत्तः अस्ति। अपि च अतः इतः परम् अस्माभिः संस्कृतशिक्षणाय नूतनपाठ्यपुस्तकानि लेखनीयानि भवन्ति। तानि पाठ्यपुस्तकानि अपि अस्माकं पाठनपद्धतिः, पाठ्यपुस्तकानि एतद्द्वयमपि कथं भवेत् इति पृच्छति चेत् प्रथमप्रश्नः, प्रथम उत्तरम् आकर्षकं भवेत्। कस्य आकर्षकं? शिक्षकस्य न, छात्राणाम् आकर्षकं भवेत्। छात्राणां चित्ताकर्षकं भवेत्, सरलं भवेत्, रोचकं भवेत्। सरलं भवेत्, रोचकं भवेत्, उपयोगी भवेत्। तत्र ये पाठाः सन्ति, पाठस्थविषयाः सन्ति, ते तस्मै रोचेरन्, ते विषयाः तस्य उपयोगिनः भवेयुः। किञ्च तस्य पाठनम् आकर्षकं भवेत्। तर्हि एव छात्राः अस्माकं समीपे आगच्छन्ति, तिष्ठन्ति। एतस्यां शिक्षानीतौ एव तत्र कश्चन विकल्पः दत्तः अस्ति। षष्ठकक्षायां, सप्तमकक्षायां वा छात्राः स्वस्य भाषा परिवर्तनं कर्तुं शक्नुवन्ति। चिन्तयतु, प्रथमकक्षायां, तृतीयकक्षायां वा कस्मिंश्चित् स्तरे सः तिस्रः भाषाः चितवान्। यदि सः षष्ठकक्षायाम् अथवा सप्तमकक्षायां भाषा परिवर्तनं कर्तुम् इच्छति, तर्हि तदर्थम् अवसरः तत्र दत्तः अस्ति। तस्य परिणामः कः? संस्कृतपाठनम् आकर्षकमस्ति, उपयोगी इति सः चिन्तयति, तर्हि अनुवर्तनं करिष्यति। नो चेत् संस्कृतं परित्यज्य अन्यभाषां गच्छेत्, अथवा अन्यभाषापाठनापेक्षया संस्कृतपाठनम् अधिकम् आकर्षकमस्ति, अन्यभाषां त्यक्त्वा संस्कृतम् आगच्छेत्। तर्हि इयं या व्यवस्था कल्पिता, भाषापरिवर्तनस्य अवसरः कल्पितः, एषः संस्कृतशिक्षणे अस्माकं वरदानमपि भवितुमर्हति, अभिशापमपि भवितुमर्हति। अतः अस्माभिः पाठनपद्धतिविषये बहु चिन्तनं करणीयं, बहु आकर्षकं करणीयं। तन्त्रज्ञानस्य, टेक्नालजी इत्यस्यापि उपयोगः करणीयः, आधुनिकपद्धतीनाम् उपयोगः करणीयः। विशेषतया भाषया, संस्कृतभाषया अभिव्यक्तेः यथा ते अभ्यासं कुर्युः, तादृशरूपेण अस्माभिः पाठनपद्धतिः आविष्करणीया। तत्र बहवः नूतनप्रयोगाः करणीयाः। शिक्षकैः अस्माभिः बहु परिश्रमः करणीयः, तर्हि अस्माकं छात्रसङ्ख्या अधिका भवेत्। एवं विद्यालयीयशिक्षायां संस्कृतशिक्षणं प्रभावी भवति। 3 वर्षाणि, 5 वर्षाणि संस्कृतपाठनं यदि प्रभावी भवति, तर्हि छात्रस्य संस्कृतभाषायाम् अधिकारः भवेत्, भाषायाम् अभिव्यक्तिसामर्थ्यं भवेत्। अपि च शिक्षकाणाम् अस्माकं छात्रवात्सल्यकारणेन, शिक्षकाणाम् अस्माकं पाठने परिश्रमकारणेन छात्राणां हृदयेषु अपि यदि वयम् अग्निप्रज्वालनं कर्तुं शक्नुमः, तर्हि ते छात्राः अग्रे गत्वा संस्कृतमेव प्रधानविषयत्वेन स्वीकृत्य संस्कृतप्रधानपाठ्यक्रमेषु प्रवेशं स्वीकुर्युः। एवम् उच्चशिक्षार्थम् अधिकसंख्यया छात्रप्रेषणे, उत्तमस्तरयुतां छात्राणां प्रेषणे विद्यालयीयशिक्षकाणां महत्तमा भूमिका अस्ति। एतां भूमिकाम् अवगत्य वयं तत्र इदानीं कार्यप्रवृत्ताः भवामः, निरन्तरं कार्यशीलाः भवामः, पुनः पुनः नवप्रयोगशीलाः भवामः, अध्ययनशीलाः भवामः।
किञ्च अद्यतनतन्त्रज्ञानादीनाम् उपयोगमपि करिष्यामः। एकं केवलं लघु उदाहरणं वदामि यत् भवन्तः सर्वे कर्तुं शक्नुवन्ति। तस्य महान् परिणामः, नानाविधाः परिणामाः भविष्यन्ति। वदामि किमित्युक्ते वयं सर्वे अपि अध्यापकाः एतत् कर्तुं शक्नुमः। आरम्भे इदानीं द्वित्रमासपर्यन्तं छात्राणां किञ्चित् संस्कृतेन सम्भाषणस्य, भाषणस्य, अभिव्यक्तेः अभ्यासं कारयामः। कमपि विषयं स्वीकृत्य 2 निमेषपर्यन्तं वक्तुम् अभ्यासं कारयतु। वा किञ्चित् लेखयित्वा सः कण्ठस्थं कृत्वा वा वदतु। कथं किं वदेत्? निमेषद्वयं कमपि विषयं स्वीकृत्य भाषणं कुर्यात्। कमपि विषयम् इत्युक्ते स्वकक्ष्यायाः पाठ्यपुस्तकेषु, अन्यविषय पाठ्यपुस्तकेषु ये विचाराः सन्ति, गणितस्य, विज्ञानस्य, पर्यावरणस्य, कमपि विषयं स्वीकृत्य निमेषद्वयं सः भाषणं सज्जीकरोतु। अथवा वर्तमान जगतः कमपि विषयं स्वीकरोतु, प्रासंगिकविषयं स्वीकरोतु। वार्तापत्रेषु ये विषयाः भवन्ति, स्वस्य नगरस्य कश्चन विषयः भवितुमर्हति। कमपि विषयं स्वीकृत्य निमेषद्वयं सः भाषणं सज्जीकरोतु। अथवा निमेषद्वयस्य कथां सज्जीकरोतु, निमेषद्वयस्य सम्भाषणं सज्जीकरोतु। अथवा निमेषद्वयस्य एकनिमेषस्य विनोदकणिकायाः सज्जतां करोतु। एवं प्रकारेण अस्माकं विद्यालयस्य सर्वे छात्राः निमेषद्वयस्य ध्वनिरूपेण, वाक्यरूपेण एवं भाषण, विनोदकणिका, कथा, सम्भाषण आदि रूपेण कथनस्य अभ्यासं कुर्यात् इति प्रथमकार्यम् अस्माभिः कारणीयम्। द्वितीयकार्यं, सर्वः अपि छात्रः सूचनीयः, भवान् एतत् निमेषद्वयस्य भाषणं वीडियो करोतु इति। सर्वः अपि मोबैल् मध्ये तस्य वीडियो कुर्यात्। निमेषद्वयतः अधिकं न, निमेषद्वयं, मैक्सिमं निमेषद्वयं। द्वितीयं घट्टः, द्वितीयचरणं तस्य वीडियो। तदनन्तरं किं करणीयं? सर्वे अपि तत् वीडियो स्वस्य फेस्बुक् मध्ये अथवा स्वस्य पितुः, मातुः, भ्रातुः कुत्रापि फेस्बुक् मध्ये अथवा इन्स्टाग्राम् मध्ये यत्र कुत्रापि सामाजिक जालपुटे, सोशल मीडिया मध्ये यत्र कुत्रापि तस्य स्थापनं कुर्यात् इति तृतीयं। चतुर्थं, तेन यत् स्थापितं तस्य व्यू इति दर्शकाः, तेषां संख्या अधिका भवेत् इति तेन तस्य बन्धुभिः, मित्रैः प्रयत्नः कर्तव्यः। पितरः, बान्धवाः सर्वे अधिकाधिकसंख्यया तत् जनाः पश्येयुः इति तेन प्रयत्नः करणीयः तैः अथवा विद्यालयजनैः। एवं 4 घण्टाः अभवन्। तदनन्तरं भवता तत्र केचन पुरस्काराः वा किञ्चित् सम्माननम् इत्यादि चिन्त्य, कक्ष्यायां 30 छात्राः सन्ति चेत् कक्ष्यायाम् अमुकः प्रथमः, द्वितीयः, तृतीयः इति निर्णयः। विद्यालये 100 छात्राः अत्र एवं भागं वहन्ति चेत् विद्यालये प्रथमः, द्वितीयः, तृतीयः इति निर्णयः। नगरे सर्वविद्यालयेषु आहत्य प्रथमः, द्वितीयः, तृतीयः इति निर्णयः। तहसील तालुका मध्ये प्रथमः, द्वितीयः, तृतीयः, जनपदे प्रथमः, द्वितीयः, तृतीयः, प्रान्ते प्रथमः, द्वितीयः, एवं प्रकारेण तस्य यदा कुर्मः तदा किं भवति? एकं तु ध्वनिरूपेण, भाषितरूपेण सोशल मीडिया मध्ये एतादृश वीडियोः 6 मासपर्यन्तं निरन्तरं सञ्चरन्ति। जनाः प्रथमवारम् एतादृश सम्भाषणं, कथा, विनोदकणिका एतत् सर्वं संस्कृतेन शृण्वन्ति। सर्वे पितरः एतत् इच्छन्ति, मम पुत्रस्य, पुत्र्याः एतत् वीडियो मम मित्राणि, बान्धवाः सर्वे पश्येयुः इति सोशल मीडिया मध्ये यदा प्रचारं कुर्वन्ति, केवलम् उत्कलप्रान्ते न, समग्र भारतदेशे, विश्वे सर्वत्र एतत् गच्छति। उत्कलछात्राणाम् एतादृश वीडियो सम्पूर्णे विश्वे सोशल मीडिया माध्यमेन
प्रतिफलितं भवेत् निरन्तरम् एवं प्रचारः भवति। प्रथमः लाभः भाषायाः चित्रपरिवर्तनं भवति समाजमानसे। द्वितीयलाभः संस्कृतेन एवं गणित विज्ञानादि पर्यावरण इत्यादि आधुनिकविषयाणां तत्र वर्णनं कर्तुं शक्यते। कश्चन बालः क्रिकेट् कमेण्टरी संस्कृते उक्तवान्, तस्य निमेषद्वये वीडियो भवति इति चिन्तयतु। उदाहरणार्थम् अहं वदामि, कथं प्रचारः भवेत्, जनानां मनसि बहु प्रभावः भवति। एतादृशं संस्कृतभाषा सर्वत्र उपयोगयोग्या उपयुज्यते, एषा वर्तमानकालिकी भाषा इति द्वितीयं स्थापनं भवति, विचारस्थापनं भवति। तृतीयं तावन्तः छात्राः तावद्वारं शृण्वन्ति किल, सर्वेपि परस्परम् अन्यस्य मम सः शृणुयात् तस्य अहं शृणोमि। कक्षायां 30 छात्राः सन्ति चेत् 30 छात्राणामपि वीडियो प्रत्येकं छात्रः शृणोति, वारं वारं शृणोति। एतेन किं भवति, पुनः पुनः ते शृण्वन्ति इति कारणेन तेषां भाषाभ्यासः भवति। सर्वेषां भाषाभ्यासः सरलतया भवति। पुनः भवतः शिक्षणं करणीयम् इत्येव नास्ति, तेनैव शिक्षणं भवति। भाषाशिक्षणं भवति, ध्वनिरूपेण शिक्षणं भवति इति अहम् इतोपि लाभानां दीर्घं सूचीं वक्तुं शक्नोमि। इदानीं समयः नास्ति, अतः द्वित्रानेव लाभान् उक्तवान्। एतादृशाः 10, 15, 20 लाभाः सन्ति, बहुविधलाभाः सन्ति। सम्पूर्णतः संस्कृतशिक्षणे एव क्रान्तिः भविष्यति। पश्यतु भवान्, संस्कृतशिक्षणे एव क्रान्तिः भविष्यति। एतेन कार्यक्रमेण समाजे अपि जनानां चिन्तननीतिपरिवर्तनं भवति संस्कृतसम्बन्धे एतेन कार्यक्रमेण। एवम् अन्यमेकं तृतीयम् उपायं वदामि। तत्र चिन्तयतु, भवान् अद्य कक्षायां पाठं कृतवान्, सर्वान् अपि पाठितवान्, कमपि पाठं पाठितवान् इति चिन्तयतु। लकारस्य तिङन्ते भविष्यत्कालरूपं पाठितवान् इति चिन्तयतु। भविष्यति, गमिष्यति, वदिष्यति, एवं क्रियापदानाम् एतानि रूपाणि पाठितवान्। पाठनानन्तरं किं करोतु, भवान् तेन तस्य रूपस्य बहु उपयोगं कृत्वा निमेषद्वयस्य कथाम् एकाम् उक्त्वा भवतः कथां भविष्यत्कालभूयिष्ठकथां ध्वनिमुद्रणं, कथायाः ध्वनिमुद्रणं करोतु। तत् वाट्सप् माध्यमेन भवतः 30 छात्रेभ्यः प्रेषयतु। एकम् असैन्मेण्ट् अपि, एतां कथां श्रुत्वा अमुक 5 प्रश्नानाम् उत्तराणि लेखनीयानि इति कथायाः अन्ते तदपि भवान् ध्वनिमाध्यमेन एव ददातु। प्रश्नानपि ध्वनिमाध्यमेन ददातु। छात्रैः तत् लिखितरूपेण पुनः भवते प्रेषणीयम् अथवा ध्वनिरूपेण पुनः भवते प्रेषणीयम् इति सूचयतु। तेन किं भवति, 5 प्रश्नानाम् उत्तराणि तेन लेखनीयानि चेत् निमेषद्वयस्य कथा तेन 10 वारं 20 वारं श्रोतव्यं भवति। श्रुत्वा सः लिखति। तदा 10-20 वारं कथां यदा शृणोति, तानि वाक्यानि तस्य स्मृतिपथे मुद्रितानि भवन्ति। प्रतिदिनं भवान् एवम् एकां कथां यदि करोति, एकमासे मासद्वये तस्य सहस्रशः वाक्यानां तत्र वाक्यानि स्वाधीनानि भवन्ति। भाषा एकवर्षाभ्यन्तरे अनेन पद्धत्या भवान् ध्वनिमाध्यमेन प्रधानां भाषां पाठयितुं शक्नोति इति। एवं प्रकारेण संस्कृतशिक्षणे नवाचाराः भवेयुः, नवप्रयोगाः भवेयुः, नवपद्धतीनाम् आविष्कारः भवेत् इति। एतदेव, एतादृशाः विचाराः एव नूतनशिक्षानीतौ अपेक्षारूपेण दर्शिताः सन्ति इति एतदपि अस्माभिः अवगन्तव्यम्। अहं विशेषतया अद्य विद्यालयीयशिक्षासन्दर्भे एव अधिकं वदामि, यतः अत्र विद्यमानेषु अधिकांशाः वयं विद्यालयशिक्षकाः, महाविद्यालय अध्यापकाः अपि सन्ति। परन्तु
प्रकृतं वयं विद्यालयीय शिक्षां संस्कृत संदर्भे सुदृढां कुर्मः चेत् तत्र सम्यक् रूपेण संस्कृतस्य भाषारूपेण पाठनं भवति। 5, 8, 10 वर्षेषु छात्राणां संस्कृतभाषायां यदि सहजतया, सरलतया, शुद्धतया, सुन्दरतया 4 पदानि मया प्रयुक्तानि। सरलतया, शुद्धतया, सहजतया, सुन्दरतया संस्कृतभाषया वक्तुम् अस्माकं छात्राः समर्थाः भवन्ति चेत् भवान् तेषां जीवने अत्यमूल्यं रत्नं दत्तवान् भवति। तदर्थम् अस्माभिः तादृशपाठनं करणीयम्। इस्रेल् देशे 2000 वर्षाणि हिब्रू भाषा मृतभाषा आसीत्। तस्याः हिब्रू भाषायाः पुनरुज्जीवनं के कृतवन्तः? हिब्रू भाषा शिक्षकाः कृतवन्तः। कथम्? एकं तु हिब्रू माध्यमेन पाठितं, ध्वनिरूपेण तस्य अभ्यासं कारितवन्तः, अपि च छात्राणां शिक्षकाणाम् एतादृशस्नेहः आसीत्। ते शिक्षकाः तादृश छात्रवत्सलाः आसन्, अपि च छात्राणां कृते तथा परिश्रमशीलाः आसन्, यत् दृष्ट्वा शिक्षकाणां स्नेहं परिश्रमं च दृष्ट्वा छात्राः अपि प्रेरिताः अभवन्। इतिहासे तत्र कथ्यते, अग्रे गत्वा छात्राः गृहे पितॄणां वचनं न श्रुतवन्तः, परन्तु शिक्षकाणां वचनं श्रुतवन्तः इति। यथा पितरः उक्तवन्तः, भवद्भिः गृहे अपि हिब्रू भाषया वक्तव्यम् इति यदा उक्तवन्तः, बालाः तदेव आरब्धवन्तः। गृहं गत्वा हिब्रू भाषया वक्तुम् आरब्धवन्तः। परिणामतः पितृभिः अपि हिब्रू भाषायाः अभ्यासः करणीयः अभवत् इति एतादृशीं परिस्थितिं निर्मितवन्तः हिब्रू भाषा शिक्षकाः। वयम् उत्कलप्रान्ते अपि शिक्षकाः वयम् एतादृशवातावरणं निर्माणं कर्तुं शक्नुमः। प्रत्येकं छात्रं वयम् एव प्रेरयितुं शक्नुमः। तदस्माभिः चिन्तनीयम्। एवं प्रकारेण वयं नूतनरूपेण संस्कृतशिक्षणं यदि चिन्तयामः तर्हि बहु प्रभावी भविष्यति। अत्र नूतनशिक्षानीतौ तत्र B.Ed पाठ्यक्रमः इतः परं 4 वर्षाणां भवेत् इति उक्तमस्ति। संस्कृतविश्वविद्यालयाः, संस्कृतमहाविद्यालयाः, संस्कृतविद्यालयाः बहुविषयकाः भवेयुः, एकविषयक संस्कृतविद्यालयः न भवेत् इति उक्तमस्ति। तत्र संस्कृत शिक्षणं मुख्यधारायाम् आनेतव्यम् इति उक्तमस्ति। मुख्यधारायाम् आनयनं नाम इदानीं तु संस्कृतविद्यालय विश्वविद्यालय सर्वे पृथक्भूताः सन्ति, तथा न भवेत् इति। तस्य आशयः द्विधा अपि भवितुमर्हति, यत् संस्कृतविद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु संस्कृतशिक्षणेन सह संस्कृतसम्बद्धविषयाणां शिक्षणमपि भवेत्, आधुनिकविषयाणामपि शिक्षणं भवेत् इति एकः विषयः भवितुमर्हति। द्वितीयविषयः, बहिः मुख्यधाराशिक्षणे BSc, BCom, LLB अथवा इंजिनियरिंग ये केऽपि विषयाः सन्ति, तत्र सर्वत्रापि संस्कृतशिक्षणमपि भवेत् इति। एवम् उभयथा अन्यत्र सर्वत्र संस्कृतं भवेत्, संस्कृतशिक्षणे आधुनिकविषयाः अपि भवेयुः इति। एतदर्थं बहवः मार्गाः सन्ति, ते अपि तत्र केचन तत्र निर्दिष्टाः सन्ति। तत्र पुनः संस्कृतमहाविद्यालयेन, संस्कृतविश्वविद्यालयेन सर्वेषां कृते वर्तमान शिक्षाव्यवस्थायां मुख्यधारायां विद्यमानछात्राणां कृते आन्लैन् रूपेण सर्टिफिकेट् कोर्स्, डिप्लोमा कोर्स्, चाय्स् बेस्ड् क्रेडिट् सिस्टम् मध्ये कतिचन कोर्सस् आफर् कर्तुं शक्यते। ड्युयल् कोर्स् इति भवति, नाम रेग्युलर् कोर्स् एकं कुर्वन्नेव सः आन्लैन् दूरस्थशिक्षामाध्यमेन अपरं कोर्स् कर्तुं शक्नोति। किञ्च एवं प्रकारेण तत्र बहवः विषयाः सन्ति, बहवः अवसराः सन्ति। तद्विषये अपि संस्कृतज्ञैः अवश्यं चिन्तनं करणीयम्। कृतसंस्कृताध्ययनः
शास्त्रीपर्यन्तम् आचार्यपर्यन्तं यः अध्ययनं कृतवान् सः अनन्तरं केवलं शिक्षकः, केवलं पुरोहितः, केवलं ज्योतिषकः भवेत् इति नास्ति। तद् भवतु, परन्तु अन्यदपि यथा भवेत् भवितुं शक्यते। राष्ट्रजीवनस्य आर्थिकक्षेत्रे, उद्योगक्षेत्रे, वाणिज्यक्षेत्रे, IT क्षेत्रे, प्रशासनक्षेत्रे, स्वास्थ्यक्षेत्रे, शिक्षाक्षेत्रे, सेवाक्षेत्रे, सर्वेषु अपि क्षेत्रेषु अस्माकं संस्कृतज्ञाः यथा कार्यं कर्तुं शक्नुयुः तथा तत्र नूतनपाठ्यक्रमाः सज्जीकर्तुं शक्यते। तदर्थं स्वातन्त्र्यं दत्तमस्ति अत्र शिक्षाव्यवस्थितौ। इत्युक्ते किम्? इदानीं यथा अस्ति तथा शास्त्री आचार्यकक्ष्याः अनुवर्तेरन्। व्याकरणशास्त्री, न्यायशास्त्री, वेदान्तशास्त्री अथवा न्याय आचार्यः, व्याकरणाचार्यः, साहित्याचार्यः एते पाठ्यक्रमाः अपि भवेयुः। अन्यविधपाठ्यक्रमान् अपि वयं चिन्तयितुं शक्नुमः। कीदृशाः पाठ्यक्रमाः? उदाहरणार्थं वदामि, इदानीं शास्त्रीकक्ष्या अस्ति। इतः परं इदानीं 3 वर्षाणाम् अस्ति। नूतनशिक्षानीत्यनुसारम् इतः परं तद् 4 वर्षाणां भवेत्। 4 वर्षाणां स्नातककक्षा, तदनन्तरं साक्षात् रिसर्च् कर्तुं शक्नोति अथवा 1 वर्षस्य स्नातकोत्तरकक्षां कर्तुं शक्नोति इति काचित् नूतनव्यवस्था आगमिष्यति। तेषु तर्हि 4 वर्षेषु प्रथमवर्षं केवलं भाषायाम् एव नैपुण्यम् उत्पादयितुं विविध अभ्यासान् कारयति। शास्त्रं ग्रन्थं किमपि न पाठयति इति चिन्तयतु। केवलं छात्रं तं भाषायां निपुणं कर्तुं विविध अभ्यासान् कारयति एकवर्षम्। अर्थात् वर्ष अवधौ छात्रः संस्कृते अधिकारी भवेत्, व्युत्पन्नः भवेत्। तथा तस्य सज्जताः कारिताः चेत् अनन्तरं 3 वर्षेषु केवलं संस्कृतं न आवश्यकम्, आङ्ग्लभाषायां, मातृभाषायां तु प्रभुत्वं भवत्येव, भाषायां वा भाषाद्वये तस्य प्रभुत्वं भवति, भाषात्रये तस्य प्रभुत्वं भवति। तत्र तस्य कम्युनिकेटिव् स्किल्स् शिक्षयतु। एवं 3 भाषासु सः प्रथमवर्षे सज्जीकरणीयः। तदनन्तरं 3 वर्षेषु ये पाठ्यक्रमाः भवेयुः 50-50, 50 अर्धार्धं विभागं करोतु। अर्धं संस्कृतशास्त्रं पाठयतु, काव्यं पाठयतु, वेदान्तं पाठयतु, व्याकरणं पाठयतु, यत्किमपि। अन्य 50% मॉडर्न् सब्जेक्ट् पाठयतु, आधुनिकविषयम्। उदाहरणार्थं प्राचीने व्याकरणं पठति, आधुनिके कंप्यूटर साइंस पठति, अथवा प्राचीन भारतीय गणितं पठति, अर्वाचीने अर्वाचीन गणितं पठति, अथवा प्राचीन विषयत्वेन वेदान्तं पठति अथवा भगवद्गीतां पठति, आधुनिक विषयत्वेन साइकोलॉजी पठति अथवा योगं पठति। तो एवं प्रकारेण बहुविध कॉम्बिनेशन्स् तत्र भवितुम् अर्हन्ति। तो एवं प्रकारेण पाठ्यक्रमः निर्मितः इति चिन्तयतु। सः अनन्तरं स्नातकोत्तरकक्षायां संस्कृते अपि गन्तुं शक्नोति। स्नातकोत्तरकक्षायां वा रिसर्च् मध्ये वा संस्कृतक्षेत्रे अग्रे गन्तुं शक्नोति अथवा मॉडर्न् फील्ड् मध्ये अग्रे गन्तुं शक्नोति। यदि आजीविका करणीया तेन स्नातकानन्तरं प्रगताध्ययनं करणीयम् इति विचारः नास्ति। आजीविका निमित्तं मॉडर्न् फील्ड मध्ये अपि सः IT क्षेत्रे वा साइंस क्षेत्रे वा यत्र कुत्रापि सः आजीविकां प्राप्तुं शक्नोति। इवन् शिक्षणक्षेत्रे अपि सः केवलं संस्कृतशिक्षकः इति नास्ति। संस्कृतशिक्षकः, योगशिक्षकः, संस्कृत कंप्यूटर् एवम् एतादृश कॉम्बिनेशन् मध्ये सः विषयद्वयस्य शिक्षकः भवितुमर्हति। तेन तस्य फुल् टैम्, कदाचित् एकः एव विषयः चेत् फुल् टैम् कार्यं न भवति। विषयद्वयमपि पाठयितुं समर्थः चेत् तेन तस्य फुल् टैम् अपायिण्ट्मेण्ट् अपि भवितुमर्हति। एवम् असीम सम्भावनाः सन्ति, असंख्य सम्भावनाः सन्ति संस्कृतक्षेत्रे। इदानीं नूतनशिक्षानीति माध्यमेन बहवः नूतनमार्गाः उद्घाटिताः भवितुमर्हन्ति। एवं प्रथमकक्षातः आरभ्य उच्चशिक्षापर्यन्तं संस्कृतशिक्षणे बहवः नूतनाः अवसराः, नूतनमार्गाः, नूतनकल्पाः इदानीम् उत्पद्यमानाः सन्ति। तदस्माकं भाग्यमस्ति। एतस्मिन् समये वयं स्मः, वयं जाताः, वयम् इदानीं
तत्र क्रियायां स्मः इति कारणेन वयम् अत्र इदानीं नवनिर्माणं कर्तुं शक्नुमः। संस्कृतशिक्षणे नवनिर्माणं, नवभवननिर्माणं, नव इतिहासनिर्माणम् एतादृशं सुन्दरं कार्यं वयं सर्वे कर्तुं शक्नुमः इति निवेद्य प्रास्ताविकरूपेण प्रमुखभूतान् अंशान् अहं निवेदितवान्। तथा तस्यां शिक्षानीतौ बहवः विषयाः सन्ति। अहं कतिचन एव बिन्दून्, परन्तु ते बिन्दवः अस्माकं मनसि स्पष्टं भवन्तु इति केवलं कतिचन बिन्दून् स्वीकृतवान्, परन्तु तान् बिन्दून् अहं विस्तरेण उक्तवान् भवतां मोदाय भवेत् इति चिन्तयित्वा। इदानीं भवन्तः कमपि प्रश्नं प्रष्टुमिच्छन्ति चेत्, स्पष्टीकरणम् अपेक्षितं चेत् कृपया पृच्छन्तु इति मम प्रार्थना। धन्यवादः महोदयः। महोदयम् अहं धन्यवादं ज्ञापयामि। अधुना एतत् अस्माकम् अध्यक्षवर्यस्य आशीर्वचनं वर्तते। अनन्तरमेव प्रश्नोत्तरसत्रम्, अनन्तरमेव शान्तिमन्त्रेण समापयामः। बहुभ्यः वर्षेभ्यः पूर्वमेव तथा सह अस्माकं मेलनम् आसीत्। अधुना दूरस्थः अपि समीपस्थः महोदयः अस्माकं परं सौभाग्यं यत् भवतः मार्गदर्शनम् अस्माभिः लब्धं वर्तते। अधुना अस्माकम् अध्यक्षवर्यं मान्यवरम् आयुष्मन्त षडङ्गी महोदयं निवेदयामि। महोदयः कृपया वाक्यद्वयेन अस्माकं कृते किञ्चित् आशीर्वचनरूपेण वदतु इति निवेदयामि। अन्यः आयुष्मन्त षडङ्गी महोदयः। उत्कल प्रांत द्वारा आयोजित आलोचना चक्रे मान्यः शास्त्री महोदयाः, प्रान्तस्य संपादक मान्यः अजित महोदयः, अन्ये सर्वे प्रांत कार्यकर्तारः, पुनश्च समस्त संस्कृत बान्धवाः, संस्कृत रुचि संपन्नाः, संस्कृत निष्ठा संपन्नाः सर्वेभ्यो मम नमस्कारः। वास्तविकम् अद्य अस्माकम् अत्यन्तम् आनन्दस्य विषयः संस्कृत भारती संगठनस्य मूलभूत कार्यकर्ता येषां नेतृत्वेन एव अधुना संस्कृत भारती वर्धिता भवति। ज्येष्ठानां शास्त्रीवर्याणां किम् आशीर्वादं प्राप्तुं, सान्निध्यं प्राप्तुं वयमद्य समर्थाः। अतः वयं सर्वे अत्यन्तं महोदयस्य निकटे कृतज्ञाः एव। वास्तविकम् आगामी शिक्षानीतौ अस्माकं द्वारा किं कर्तुं शक्यते, संस्कृतक्षेत्रे कथं क्रान्तिः आनेतुं शक्यते, अस्मिन् विषये महोदय यत् अस्मान् प्रोत्साहितवान् तदर्थं वयम् अत्यन्तं धन्याः। अस्माकं सर्वेषां संस्कृतज्ञानाम् उत्तरदायित्वम् अधुना वर्धितं, येन प्रकारेण महोदयस्य भाषया यथा किं संस्कृतक्षेत्रे नवनिर्माणं कर्तुं शक्यते, अतः बहु नूतनाः आयामाः अपि आवश्यकाः भवन्ति। तदर्थं वयं सर्वे प्रचोदिताः भवामः, अधिक कार्यतत्पराः यदि भवामः। नूनं केन्द्र सर्वकार पक्षतः यत् स्वप्नः समर्थ भारतस्य संस्कृतक्षेत्रे संस्कृतं यथा प्रति क्षेत्रं प्रति गच्छति इति या भावना, एतत् सर्वं नूनं सफलं भविष्यति। अस्मिन् अवसरे सर्वेषां कृते अहं पुनः पुनः मम अभिनन्दनं ज्ञापयित्वा विरमामि। नमस्कारः। धन्यवादः मान्यः षडङ्गी महोदयः। यथा महोदयस्य भाषणकाले एकः प्रसङ्गः समागतः यत् 24 दिनाङ्कादारभ्य 30 दिनाङ्कपर्यन्तम् अस्माभिः प्रेषणीयमस्ति। केन्द्रसर्वकारस्य निवेदनमस्ति अस्माकं समूहत्रये उत्कलराज्यस्य यत् वाट्सएप् समूहत्रयं वर्तते संस्कृतभारत्याः, तत्र मया प्रेषितमस्ति तत् पत्रं किं करणीयं
तदपि तत्र उल्लिखितं वर्तते। यदि भवतां तत्र संशयः अस्ति कृपया मम कृते वदन्तु, अहं समाधानं दातुं चेष्टां करोमि। पुनश्च अस्माकं भवतां ये मित्राणि अस्माकं बान्धवाः अन्ये समूहेषु वर्तन्ते शिक्षकाः अध्यापकाः, तेभ्यः अपि एतद् अवश्यं प्रेषयन्तु। तद् अवश्यम् अस्माभिः करणीयमस्ति, संस्कृतार्थं करणीयमस्ति। अतः पुनः पुनः भवत्सु मम निवेदनं तत् कृपया पठन्तु, प्रेषितमस्ति, अवलोकयन्तु, संशयः अस्ति चेत् पृच्छन्तु, अग्रे सारयन्तु। अधुना अस्माकं प्रान्त शिक्षणप्रमुखं मानसभ्रातरं निवेदयामि, कृपया प्रश्नोत्तरसत्रम् आरम्भं करोतु इति। मानसभ्राता डॉक्टर मानस रंजन साहू। मानसभ्राता शृणोति? अस्तु, सर्वेषां कृते मम नमस्कारः। इदानीं महोदयः प्रश्नः अस्ति अस्माकं डॉक्टर नवीन कुमार प्रधान महोदयस्य अनन्तरं विरजा प्रधान महोदयस्य प्रश्नः। उच्चविद्यालयस्तरे संस्कृतं कथम् अनिवार्यं भविष्यति, तत्र अस्माकं किं कार्यं भवेत् इति प्रश्नः। प्रश्नं पुनः अहं स्मारयामि। भवता प्रश्नः पृष्टः उच्चविद्यालयस्तरे संस्कृतं कथम् अनिवार्यं भविष्यति इति प्रश्नः आसीत्। मम उत्तरमस्ति अनिवार्यं न भविष्यति इति। असम्भवं। प्रकृतकाले अग्रिमकेषुचित् वर्षेषु अनिवार्यम् इति न भविष्यति, अथवा यदा कदापि अनिवार्यम् इति न भविष्यति। अस्माकं चिन्तनरीति परिवर्तनीया। कदापि कापि भाषा कोऽपि विषयः अनिवार्यम् इति इतः परं न भविष्यति। यतः अनिवार्यम् इति यदा वदति तदा विरोधः आगच्छति, पॉलिटिकल इश्यू भवति। अतः अस्माभिरपि अनिवार्यं भवेत् इति डिमाण्ड् न करणीयम्, अपेक्षा अपि न करणीया। अतः अनिवार्यशब्दं विस्मरामः। तर्हि संस्कृतं सर्वैः पठितं भवेत्, व्यापकतया पठितं भवेत् इति कथं भवेत् इति प्रश्नं, तस्य रिफ्रेमिंग ऑफ द क्वेश्चन, प्रश्नस्य पुनर्लेखनं पुनर्विन्यासः क्रियताम्। तर्हि पॉपुलर भाषा कथं भवेत्, तत्रापि एतावत् पर्यन्तं यैः कारणैः संस्कृतम् अधीतं पठितं पाठितम् अद्यपर्यन्तम् आगतं, तैः कारणैः इतः परं संस्कृतरथः अग्रे न गमिष्यति। अद्यपर्यन्तं कैः आधारैः आगतं, सर्वकारस्य कृपया सर्वकारस्य आश्रयेण आगतं, मठमन्दिराणाम् आश्रयेण आगतं, संस्कृतं स्कोरिंग सब्जेक्ट इति कारणेन आगतं, समाजे संस्कृतविषये किञ्चित् सद्भावः इत्यादि तेन कारणेन आगतं, संस्कृतमहाविद्यालयेषु विश्वविद्यालयेषु छात्रावास अथवा गुरुकुलादिषु छात्रावासव्यवस्था, भोजन आवासादि व्यवस्था, स्कॉलरशिप व्यवस्था इत्यादीनि सन्ति इति कारणेन अपि अद्यपर्यन्तं संस्कृतम् आगतम्। इतः परं तैः कारणैः संस्कृतरथः अग्रे न गमिष्यति। एते आश्रयाः इतः परं न भविष्यन्ति। केवलं बलद्वयेन बलत्रयेन इतः परं संस्कृतम् अग्रे व्यापकं भविष्यति। प्रथमं संस्कृत शिक्षण पद्धतिः या अस्ति, विधिः या भवति, पाठ्यक्रमः वा, तस्य आकर्षकता कारणेन छात्रसंख्या वर्धेत। एकं प्रथमं वयं कथं पाठयामः इति तदवलम्ब्य छात्रसंख्या वर्धेत। द्वितीयम् अस्माकं पाठ्यक्रमाः कथं जीवनोपयोगिनः भवन्ति इति वयं तदनुकूल पाठ्यक्रम पाठ्यरचनां यदि कुर्मः तर्हि जीवनोपयोगिता कारणेन शास्त्राणि अपि लोकाभिमुखानि भवन्ति चेत् लोकोपयोगीनि भवन्ति चेत् अधीतानि भवेयुः, नो चेत् शास्त्राणि अपि अधीतानि न भविष्यन्ति। एवं
संस्कृतस्य लोकोपयोगिता लोकाभिमुखता कारणेन भविष्यति इति तृतीयं कारणं संस्कृतशिक्षणं यदि संस्कृतछात्राय आजीविकां ददाति, केवलं शिक्षकवृत्तिः, पौरोहित्यवृत्तिः, ज्योतिषकवृत्तिः न, अन्यवृत्तिः अपि यदि संस्कृतशिक्षणं प्रददाति, तादृशशिक्षणं यदि वयं दातुं शक्नुमः तर्हि छात्राः आगच्छन्ति, तदा संस्कृतं लोकोपयोगी भविष्यति। चतुर्थं, संस्कृतछात्रः संस्कृताध्ययनानन्तरं समाजे मुख्यधारायां यत्र कुत्रापि गन्तुं शक्नुयात् इति तादृशं शिक्षणं यदि वयं दद्मः तर्हि लोकोपयोगी भवेत्। अत्र छात्रसंख्या वर्धेत। एकं लघु उदाहरणं वदामि। अत्र नूतनशिक्षानीतौ विद्यालयीयशिक्षायां AI टेक्नालजी विषये पाठनीयं, परिचयः दातव्यः इति उक्तमस्ति। AI टेक्नालजी इत्युक्ते किम् इति संस्कृतज्ञाः कति जनाः जानन्ति? AI इत्युक्ते आर्टिफिशियल् इंटेलिजेन्स् इति। चैना देशे प्रैमरी स्कूल् मध्ये आर्टिफिशियल् इंटेलिजेन्स् पाठनं कुर्वन्ति, 10 वर्षेभ्यः कुर्वन्तः सन्ति। वयम् इदानीं शिक्षानीतौ उक्तवन्तः सेकेण्डरी लेवल् मध्ये AI इंट्रोड्यूस् करणीयम् इति। संस्कृतशिक्षणे 10 वर्षानन्तरमपि यदि वयम् अस्माकं टूल्स् मध्ये संस्कृतविद्यालये शास्त्रीकक्षायां प्राक्शास्त्रीकक्षायां AI इंट्रोड्यूस् कर्तुं शक्नुमः वा न वा मम मनसि सन्देहः अस्ति। उदाहरणार्थम् अहम् उक्तवान्, एवं टेक्नालजी येन वेगेन गच्छन् अस्ति, डिजिटल इंडिया दिशि डिजिटल टेक्नालजी, 3D टेक्नालजी, 7D टेक्नालजी, वर्चुअल टेक्नालजी दिशि भारतं येन वेगेन गच्छन् अस्ति, तेन सह यदि संस्कृतज्ञाः वयमपि धावितुं शक्नुमः तर्हि संस्कृतम् अग्रे गमिष्यति, नो चेत् संस्कृतं पृष्ठतः स्थास्यति। तर्हि एतादृश परिवर्तनं संस्कृतक्षेत्रे कैः आनेतव्यं? गवर्नमेंट द्वारा न, संस्कृतज्ञैः अस्माभिः एव आनेतव्यम्। अतः अनिवार्यं कदा भविष्यति इति मा पृच्छतु। किञ्चित् दिनपूर्वं कश्चन माम् एतं प्रश्नं पृष्टवान्। नरेन्द्र मोदी महोदयः एतादृश संस्कृतप्रेमी अस्ति, रमेश पोखरियाल महोदयः एतादृश संस्कृतप्रेमी अस्ति, किमर्थं प्रथमकक्षातः संस्कृतम् अनिवार्यं न करोति इति प्रश्नं पृष्टवान्। अहं तस्मै उत्तरम् उक्तवान्, भवान् भवतः गृहे संस्कृतभाषाम् अनिवार्यं कर्तुं शक्नोति वा? भवान् भवतः संस्कृतकक्षायाम् अनिवार्यां भाषां कर्तुं शक्नोति वा? भवतः विद्यालये अनिवार्यतया संस्कृतभाषा भवति वा? यावत् पर्यन्तं भवतः गृहे भवतः कक्षायां संस्कृतभाषा अनिवार्या न भवति, यावत् पर्यन्तं संस्कृतविद्यालये संस्कृतभाषा अनिवार्या न भवति, यावत् पर्यन्तं संस्कृतविश्वविद्यालये प्रातरारभ्य रात्रिपर्यन्तं सर्वः व्यवहारः संस्कृतेन न भवति, तत्र यावत् अनिवार्या नास्ति तावत् अन्यत्र यत्र कुत्रापि अन्ये एकेपि संस्कृतम् अनिवार्यं न कुर्वन्ति इति अवगत्य वयं परिवर्तनं चिन्तयामः। परिवर्तनम् अस्मत्तः भवेत्, अस्मासु परिवर्तनं भवेत्। अग्रिमप्रश्नः। महोदयः ईश्वरचन्द्रगड्त्या महोदयः प्रश्नं पृच्छति। CBSE मध्ये अधुना द्विभाषासूत्रं कार्यं करोति। नूतनशिक्षानीतौ तत्र त्रिभाषासूत्रेण पाठनं भविष्यति वा? इदानीं 9वी, 10वी, 11वी, 12वी कक्षासु द्विभाषासूत्रं कार्यं करोति। नूतनशिक्षानीतिमध्ये त्रिभाषासूत्रद्वारा पाठनं भविष्यति वा इति प्रश्नः। CBSE मध्ये एवम् अस्ति, 6, 7, 8 कक्षासु त्रिभाषासूत्रमस्ति, 9, 10योः द्विभाषासूत्रमस्ति, 11, 12 कक्षयोः एकभाषासूत्रमस्ति CBSE मध्ये। नूतनशिक्षानीतौ प्रथमकक्षातः 8 कक्षापर्यन्तं त्रिभाषासूत्रम् उक्तमस्ति। 9, 10योः अथवा 11, 12योः विषये
कोऽपि उल्लेखः नास्ति। परन्तु विदेशी भाषाणां पाठनविषये उक्तं, क्लासिकल लैंग्वेजेस पाठनविषये उक्तम्। अतः इदानीं भवद्भिः उत्कलप्रान्ते जागरूकता करणीया। यदि नवम दशमयोः त्रिभाषासूत्रं नास्ति तर्हि इदानीं यत् अष्टम नवम दशम कक्षासु अस्ति तत् अधः गमिष्यति। षष्ठ सप्तम अष्टम अथवा प्रथमतः अष्टम एवं भवेत्। प्राथमिकविद्यालयेषु शिक्षकनियुक्तिः न विषयशिक्षकनियुक्तिः न भवति, जनरल शिक्षकनियुक्तिः भवति। तदा संस्कृतशिक्षकाणां नियुक्तिः अपि न भविष्यति। अन्यजनाः संस्कृतं पाठयेयुः। एवम् अपि च नवमदशमयोः संस्कृतं नास्ति चेत् अग्रे अपि न भविष्यति, तदा उच्चशिक्षायामपि न भवेत्। अतः तत्र जागरूकता करणीया। राज्ये एतादृशं न भवेत् इति प्रयत्नः करणीयः अस्माभिः। धन्यवादः महोदय। इदानीं रमाकान्तशः महोदयः वदति, संस्कृतसम्भाषणपाठनस्य प्रशिक्षणं ये प्राप्तवन्तः ते शिक्षकाः तु निश्चयेन उत्तमतया पाठयेयुः। अन्येषां शिक्षकाणां कृते प्रशिक्षणव्यवस्था का? प्रत्येते स्वस्य पाठननिरताः गोपयितुं संस्कृतशिक्षकाः नूतनशिक्षानीतेः विरोधं कुर्युः। अत्र तेषां प्रशिक्षणविषये व्यवस्था का पृच्छति? तदेव तत्र इतः परं राष्ट्रियपाठ्यचर्या, अनन्तरं राज्यपाठ्यचर्या, अनन्तरं नूतनपाठ्यपुस्तकानां लेखनं, तदनन्तरं तेषां नूतनपुस्तकानां पाठनं कथम् इति शिक्षकाणां प्रशिक्षणम् इति एवं 4 घट्टाः सन्ति। तत्र अस्माकं सक्रियता अपेक्षिता। कदाचित् यदि राज्यस्य यतः केषाञ्चित् विषयाणाम् अवगमनम् अधिकारिणां न भवेत्, शिक्षासम्बद्ध अधिकारिणाम्, अस्माभिः संस्कृतज्ञैः जागरूकतया अधिकारिणः उक्त्वा कार्यं साधनीयम्। अनुभवद्वयं वदामि, अनुभवत्रयं। यथा 1987 मध्ये कर्णाटके यदा संस्कृतमाध्यमेन पाठनाय पाठ्यपुस्तकानि रचितानि, शिक्षकप्रशिक्षणं न चिन्तितम् इति कारणेन शिक्षकाणां सर्वे विरोधः आगतः, महती हानिः जाता। अग्रिमवर्षे शिक्षकाणां प्रशिक्षणं कृतं, तेन कालक्रमशः परिवर्तनम् आगतम्। राजस्थाने 8 वर्षेभ्यः प्राक् संस्कृतभारत्याः प्रयत्नेन संस्कृतमाध्यमेन पाठनाय नूतन पाठ्यपुस्तकानां निर्माणम् अभवत्। 6ष्ठ कक्षातः 6ष्ठ कक्षायाः 8म कक्षायाः च। परन्तु किञ्चित् पाठ्यपुस्तकानि अपि शिक्षकाणाम् अनुभवाभावात्, ज्ञानाभावात् पाठ्यपुस्तकानि अपि किञ्चित् कठिनानि अभवन्। शिक्षकप्रशिक्षणं विना एव साक्षात् तस्य प्रयोगः आरब्धः इति कारणेन शिक्षकाः पाठयितुं न शक्तवन्तः। सर्वत्र विरोधः आगतः। पुस्तकानि प्रतिस्वीकरणीयानि अभवन्, तिरस्कृतानि अभवन्। तदनन्तरम् अद्यपर्यन्तं पुनः इदानीं नूतनम् एतत् कर्तुं न शक्तवन्तः। तदर्थम् इदानीं महाराष्ट्रे नूतनपुस्तकानि आगतानि संस्कृतमाध्यमेन पाठनाय। अनुक्षणमेव पाठ्यपुस्तकं यथा आरब्धम् अनुक्षणमेव संस्कृतभारती कार्यकर्तारः, पुनः कालिदासविश्वविद्यालयस्य प्राध्यापकाः मिलित्वा तत्र राज्यसर्वकारस्यापि सामान्य सहयोगं प्राप्य जिल्ला मध्ये शिक्षकप्रशिक्षणं कृतवन्तः। तेन इदानीं 70% शिक्षकाः नूतनपद्धत्या पाठनम् अङ्गीकृतवन्तः। इतरेषाम् इदानीं मनःपरिवर्तनस्य प्रयत्नः प्रचलति। एवं शिक्षकप्रशिक्षणं भवेत् इति राज्ये विद्यमान संस्कृतशिक्षकाः वयं सर्वे अपि प्रयत्नं कुर्याम। धन्यवादः महोदय। इदानीं डॉक्टर पद्ममित्र श्रीनिवास महोदय पृच्छति, संस्कृते MA नेट् प्राप्यति जनाः जनरल यूनिवर्सिटी मध्ये सर्वे न प्राप्नुवन्ति, तर्हि संस्कृत प्लस् सैन्स् पठित्वा किं तस्य वृत्तेः अवसरः आधुनिक विश्वविद्यालय मध्ये भवितुम् अर्हति वा? तत्र अवकाशः कथम् भवेत् इति मम भाति। तत्र विश्वविद्यालये पाठनीयं चेत् इदानीं स्नातकस्तरे सः
प्राचीनम् अर्वाचीनम् इति विषयद्वयं स्वीकृत्य पठति चेत् अनन्तरं स्नातकोत्तरस्तरे आधुनिकविषये सः स्नातकोत्तर उपाधिं प्राप्नोति, PhD अपि आधुनिकविषये प्राप्नोति चेत् अत्र मूलभूतसंस्कृतज्ञानं भवति, आधुनिकज्ञानमपि भवति, आधुनिकक्षेत्रे सः गन्तुं शक्नुयात् इति एवं कश्चन संस्कृतशिक्षणक्रमः अस्माभिः इदानीं कल्पनीयः। तस्य केवलं शिक्षणक्रमं कल्पयति चेत् पर्याप्तं न भवति, अस्माभिः तस्य मार्केटिंग अपि करणीयं भवति। मार्केटिंग इति अहं शब्दप्रयोगं कृतवान्। सोशल मीडिया इत्यादीनां द्वारा समाजे तत्र एतदर्थम् एक्टिविस्ट कार्यम् अस्माभिः करणीयं भवति, तर्हि भवेत्। महोदयः इदानीं गदाधर प्रधान महोदय प्रश्नं पृच्छति, संस्कृतभारत्या कार्यकर्तारः ये संस्कृतशिक्षकाः न सन्ति ते नूतनशिक्षानीतिदिशि संस्कृताय किं कर्तुं शक्नुवन्ति, तेषां किम् उत्तरदायित्वम् इति। यथा इदानीम् अस्माभिः संस्कृतेन सह आधुनिकविषयाणां योजनं करणीयमस्ति किल, तत्र स्थाने स्थाने यदि इदानीं तदर्थं सामग्री निर्माणं करणीयं, यथा उदाहरणार्थं NCERT इत्यस्य विज्ञान गणित समाजविज्ञान पाठ्यपुस्तकानि यानि हिंदी भाषया आंग्लभाषया सन्ति प्रथमकक्षातः द्वादशकक्षापर्यन्तं तेषां सर्वेषां पुस्तकानां संस्कृतानुवादः संस्कृतसंवर्धनप्रतिष्ठानेन कृतः। तानि सर्वाणि अपि पुस्तकानि संस्कृतभाषया इंटरनेट मध्ये जालपुटे संवर्धनप्रतिष्ठानस्य जालपुटे भवन्तः निःशुल्कं प्राप्तुं डाउनलोड कर्तुं शक्नुवन्ति इति एवं सामग्री निर्माणं तत्र यथा कृतं तथा उत्कलप्रान्ते अपि भवन्तः विद्यालयीय शिक्षा पाठ्यक्रमाणाम् अथवा स्नातकस्तरे नूतनविषयाः ये केऽपि संस्कृतशिक्षणे आनेतव्याः स्किल्स् सम्बन्धे इदानीं भिन्न भिन्न स्किल्स् विषयाः तत्र विद्यालयेषु सन्ति किल, तेषां विषयाणां पुस्तकानि इत्यादीनि इदानीं पॉलिटिकल साइंस हिस्ट्री इकोनॉमिक्स केमिस्ट्री ये केऽपि विषयाः स्युः एतादृशानां संस्कृतेन पाठनाय सामग्री निर्माण कार्ये ते सहयोगं कर्तुं शक्नुवन्ति। अथवा संस्कृत वाङ्मये विद्यमान यत् ज्ञानमस्ति अद्य लोकोपयोगी ज्ञानं तस्य बहिः आनयनाय यत् शोधकार्यं करणीयं तत् संस्कृतज्ञः एवं आधुनिकविषयज्ञः मिलित्वा शोधकार्याणि कर्तुं शक्नुवन्ति इति द्वितीयकार्यम्। तृतीयकार्यम् एतादृशज्ञान लोकोपयोगी वर्तमानकालोपयोगी ज्ञानं यत् संस्कृते अस्ति तस्य बहिः प्रकाशनाय लेखनानि अथवा सोशल मीडिया मध्ये प्रचारः, समाजे संस्कृतानुकूल वायुमण्डल निर्माणाय किं किं करणीयम् इत्यादीनि एतादृशानि कार्याणि कर्तुं शक्नुवन्ति। चतुर्थं नूतन कोर्सस् किं किं भवितुमर्हति इति एवं विषयम् अग्रे नेतुम् एते सर्वे प्रयत्नं कर्तुं शक्नुवन्ति, सहयोगं साहाय्यं कर्तुं शक्नुवन्ति। इदानीं प्रकृतम् आधुनिकविषयाणां संस्कृतस्य च मध्ये डिस्कनेक्ट अस्ति, सम्पर्कविच्छित्तिः अस्ति। पुनः अस्माभिः कनेक्षन् करणीयम्, योजनं करणीयं, तदा एव करेंट पास भवति, विद्युत् प्रवाहः भवति। सो डिस्कनेक्ट इदानीं पुनः कनेक्ट करणीयम्। वर्तमान जगता सह वर्तमान विषयैः सह भविष्यतः भारतेन सह अस्माभिः संस्कृतस्य योजनं करणीयम्। महोदय धन्यवादः। उत्तरं तु अर्धाधिकं प्राप्तं, तथापि शान्तनुकुमार बारिक महोदय अधिवक्ता अस्ति, तस्य प्रश्नः अस्ति, इंजिनियरिंग मध्ये मेडिकल आदि शिक्षाक्षेत्रे संस्कृतभाषामाध्यमेन कथं शिक्षादानं भविष्यति, तत्र किं कर्तुं शक्नुमः? उत्तरम् अर्धाधिकम् आगतमस्ति, तथापि तत्र
इदानीं तत्र सर्वत्र क्रेडिट चॉइस बेस्ड क्रेडिट सिस्टम व्यवस्थया ह्यूमैनिटीस् अथवा सोशल साइंसेस् विषयाणां पाठनस्य अवसराः भविष्यन्ति नूतनशिक्षानीत्यनुसारम् ऑप्शनल सब्जेक्ट रूपेण अतिरिक्त रूपेण ते स्वीकुर्वन्ति। इदानीं संस्कृत वाङ्मयस्थ विषयाः एतादृशाः बहवः तेषामपि उपयोगी विषयाः सन्ति। उदाहरणार्थं भारतीय गणितं तेषां सर्वेषां कृते उपयोगी भविष्यति। लॉजिक इति न्यायशास्त्रे ये विषयाः सन्ति ते अपि तेषाम् उपयोगी भवति। अथवा धर्मशास्त्र विषयाः सन्ति लॉ स्टूडेंट्स कृते उपयोगी भवितुम् अर्हन्ति। लॉजिक इति यदस्ति चिन्तनं तत् बुद्धेः परिष्कारं करोति। इंजीनियरिंग छात्राणां कृते तस्य उपयोगः भवितुम् अर्हति। अथवा सिद्धांत शिरोमणि इति ग्रन्थः अस्ति, यन्त्राणां वर्णनमस्ति। मेकानिकल इंजीनियरिंग छात्राणां कृते सिद्धांत शिरोमणि ग्रन्थस्य पाठनस्य नूतन पाठ्यक्रमं रचयतु। अथवा मयमतम् इति आर्किटेक्चर विषयक ग्रन्थः मयमतम् इति तस्य सिविल इंजीनियरिंग छात्राणां कृते मयमतस्य एकं पाठ्यक्रमं रचयतु इति। एवम् उपविश्य चिन्तयति चेत् 100 पाठ्यक्रमाः इदानीं 100विध छात्राणां कृते कोर्सेस् मध्ये कॉलेजेस् मध्ये वयं ऑफर नाम दातुं शक्नुयामः। एवं बहुविध कल्पनाः भवितुम् अर्हन्ति। धन्यवादः महोदय। अन्ये ये प्रश्नाः सन्ति प्रायतः व्याख्यामध्ये चर्चामध्ये तेषाम् उत्तरं परिप्राप्तवन्तः। एते प्रश्नाः आसन्। धन्यवादः। धन्यवादः मानस भ्राता। अधुना नवीनभ्रातरं निवेदयामि अस्माकं सहप्रान्त सम्पादकः कृपया धन्यवादार्पणं करोतु। नवीनभ्राता शृणोति? डॉक्टर नवीन प्रधानः। हरि ओं। नवीनभ्राता शृणोति वा? शेषदेव भ्राता नवीन भ्राता अस्ति? शेषदेव भ्राता नवीन भ्राता अस्ति वा? अस्ति किन्तु म्यूट् अस्ति। स्पीकर् म्यूट् अस्ति। कृपया नवीन भ्राता धन्यवादार्पणं करोतु। अनम्यूट करोतु। म्यूट अस्ति। नवीन भ्राता म्यूट अस्ति। धन्यवादः। महोदय। महोदय आरम्भं करोतु। श्रूयते। आरम्भं करोतु। महोदय शृणोमि। शृणोमि महोदय। शृणोमि महोदय। महोदय धन्यवादः अभवत् इति चिन्तयतु। वन्दे संस्कृत मन्ये तत्र समस्या वर्तते नेटवर्क कारणात्। अतः अस्माकम् अद्य अन्यस्य कृते राज्यगुणं भवतु। औपचारिकतायाः आवश्यकता नास्ति। मङ्गलश्लोकेन समाप्तं कुर्मः। वयं सर्वे परिवारसदस्याः गृहसदस्याः किमर्थं परस्परं धन्यवादः। सर्वेभ्यः धन्यवादः। मङ्गलश्लोकेन समापयामः। संस्कृतभारती महोदयाय अहं धन्यवादं ज्ञापयामि। अत्र अस्मिन् समूहे समागतेभ्यः सर्वेभ्यः कार्यकर्तृभ्यः अपि
मम हृदयस्य गभीरतम प्रदेशात् धन्यवादं ज्ञापयामि। दमयन्ती भगिनी कृपया शान्तिमन्त्रं करोतु। दमयन्ती भगिनी शृणोति मम वचनम्? आं शृणोमि। अस्माकं दमयन्ती भगिनी प्रान्त महिला प्रमुखा अस्ति, अध्यापिका वर्तते सरसरा महाविद्यालये। कृपया शान्तिमन्त्रं करोतु। सभां समापयामः। आमां शान्तिमन्त्रः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। शुभरात्रि। सर्वेभ्यः नमो नमः।